नमस्ते प्रियप्रेक्षकाः। अत्र श्रीमदा मेल्पत्तूर् नारायणभट्टपादेन विरचितात् श्रीमन्नारायणीयात् क्षीरसागरमथनं कूर्मावतारम् इति 27तम दशकात् समुद्धृतः नवमः श्लोकः अहमत्र पठामि। उद्दामभ्रमणजवोन्नमद् गिरीन्द्रन्यस्थैग स्थिरतरहस्तपङ्कजां त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदाः उद्भ्रान्ताः नुनुवुः उपात्तपुष्पवर्षाः। अथ श्लोकस्य पदच्छेदः। उद्दामभ्रमणजवोन्नमत् गिरीन्द्रन्यस्थैकस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदात् उद्भ्रान्ताः नुनुवुः उपात्तपुष्पवर्षाः। अनन्तरम् अन्वयः। उद्दामभ्रमणजवोन्नमद् गिरीन्द्रन्यस्थैक स्थिरतरहस्तपङ्कजां त्वां विधिगिरिशादयः प्रमोदात् उद्भ्रान्ताः अभ्रान्ते उपात्तपुष्पवर्षाः नुनुवुः। अन्ते सारांशश्च। अतिशक्तमथनवेगस्य हेतोः उन्मदन्तं मन्दरपर्वतम् अधः एव स्थापयितुं पर्वतस्य उपरि स्थितं भवत्हस्तं प्रेक्ष्य अम्बरवासिनः ब्रह्मा शिव देवाश्च सन्तुष्टाः भूत्वा भवन्तं स्तुवन्तः हर्षातिरेकेण पुष्पवृष्टिं चक्रुश्च। इति श्लोकस्य सारांशः। धन्यवादः।